वेङ्कटेशाय नमः। अथ श्री सूर्यस्तोत्रम् विनियोगः। ॐ अस्य श्री भगवत् सूर्यस्तोत्रमहामन्त्रस्य अगस्त्यऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, ह्रां बीजं, ह्रीं शक्तिः, हुं कीलकं, श्रीसूर्यनारायणदेवता प्रसादसिद्ध्यर्थे पाठे विनियोगः। ध्यानं ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकारः येन जाता नमामि ताम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्युजरा व्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् नादित्याय नमो नमः। कमलासनदेवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुलमादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्त्यकरं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकारः येन जाता नमामि ताम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्युजरा व्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् नादित्याय नमो नमः। कमलासनदेवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुलमादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्त्यकरं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकारः येन जाता नमामि ताम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्म मृत्युजरा व्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्ष्यन् नादित्याय नमो नमः। कमलासनदेवेश कर्मसाक्ष्यन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्त्यकरं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकारः येन जाता नमामि ताम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्म मृत्युजरा व्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्ष्यन् नादित्याय नमो नमः। कमलासनदेवेश कर्मसाक्ष्यन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्त्यकरं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकारः येन जाता नमामि ताम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्म मृत्युजरा व्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्ष्यन् नादित्याय नमो नमः। कमलासनदेवेश कर्मसाक्षिन्नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्त्यकरं चैव सर्वाभीष्टप्रदायकम्।